Кришна. Харе Кришна. Я вот думала, звонить, не звонить вообще Ачарье, если народу нет. Саша, Хотите? тоже Саша, наверное, должен прийти, он дома. Звонить, наверное. Идет, говорит. А нас так мало. Эх.
हरये नमः. हरये नमः. Еще звук не подключен. न श्रूयते. आम्. न श्रूयते आचार्य. हरि ओम श्रूयते. आम् आम् इदानीं श्रूयते. जन्माद्यस्य तोन्मयादितरतश्चार्थेष्वभिघ्नस्वराट् तेने ब्रह्मवर्गाय आदिकवये मुह्यन्ति यं सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकोऽहं सत्यं परं धीमहि धर्मप्रोद्यतकैतवत्सपरमो निर्मत्सराणां ददां वेद्यं वस्तुमत्र वस्तुशिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यपरुध्यते कृतभिः शुश्रूषभिस्तत्त्वनात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिकाः भुवि भावुकाः हरेर्मः नवर्तितव्यं तदधर्मबन्धो धर्मेण सत्येन च वर्तितव्ये ब्रह्मावर्ते यत्र यजन्त्यग्नैः यज्ञेश्वरं ब्रह्मवितान यज्ञः यस्मिन् हरिः भगवान् युज्यमानः इष्टात्ममूर्तिः यजतां शं तनोति कामान् अमोघान् स्थिरजङ्गमानाम् अन्तर्बहिर्वायुरिव आवेश इव ईश आत्मा एतदभूत्. अनन्तरं परीक्षिता एवमादिष्टः सकलिः जातवेपतुः तम् उद्यतासिम् आह इदं दण्डपाणिम् इव उद्यतम्. यदा परीक्षित राजः वर्तते, यदा परीक्षित राजः एवम् उवाच. किमुवाच परीक्षित राजः? मद्राज्ये तव वासः मास्तु अत्राहमेव अधिकारी इति यदा अवोचत् तदा कलिः आसीत्. कलेः शरीरे कंपनं संजातं. सः इदानीं वेपमानशरीरः. कलिः खड्गधारिं दण्डपाणिः यथा यमः भवति, यमः इव दृश्यते इदानीं परीक्षित राजः इति मत्वा सः राजानं प्रति नमस्कृत्य कलिः याचमानः वर्तते. तम् उद्यतासिम्, असिः नाम खड्गः, उद्यत खड्गं गृहीत्वा परीक्षित राजः अवोचत् त्वां हनिष्ये इत्यवोचत्. अतः तदानीं यथा दण्डपाणिः यमः भवति तं दृष्ट्वा जनाः यथा वेपमानाः भवन्ति तद्वदिव अयमपि कंपितशरीरः अयं कलिः राजानं दृष्ट्वा तस्मिन् समीपे प्रार्थनां करोति. यत्र क्वाथ वत्स्यामि सार्वभौम तवाज्ञया लक्ष्ये तत्र तत्रापि त्वाम् आत्तेषु शरासनम्. इदानीं कलिः वदति, भवान् सार्वभौमः वर्तते, तव आज्ञया अहम् आर्यावर्तं विहाय अन्यत्र अहम् उषितुं शक्नोमि. अन्यत्र यद्यपि गन्तुम् अहं समर्थः, परन्तु बहुदूरे वासं करोमि. अथापि यत्र यत्र गच्छामि, यदा अहं मम चक्षुषी निमीलयामि तदानीं खड्गधारी भवानेव मत्पुरतः आविर्भूतो भवति. धनुर्धारिणं भवन्तम् एव अहं सर्वदा पश्यामि. तव स्मृतिरेव मम जायते. अतः अत्यन्तं भयं भवति मम इति कलिः राजानं प्रति उवाच. तन्मे धर्मभृतां श्रेष्ठस्थानं निर्दिष्टुमर्हसि यत्रैव नियतो वत्स
आतिष्ठन् ते अनुशासनम्। अतः भवान् अन्यत्र गन्तुमपि नाहं समर्थः, अत्र स्थातुमपि इदानीं नाहं समर्थः। अतः भवान् एवं करोतु, मयि कृपां करोतु, दयां करोतु। किं कर्तव्यं त्वया इदानीं? मत्प्रति, मां प्रति इदानीं भवान् किञ्चित् स्थानं स्थातुं प्रदेहि। केवलं तव आज्ञां शिरसि धृत्वा, तव आज्ञां शिरसि धृत्वा तस्मिन्नेव स्थले अहं वसामि, नान्यत्र कुत्रापि गच्छामि। अतः भवान् इदानीं मां प्रति आदेशं करोतु, कुत्र अहं वसामि, कुत्र अहं वसितुं शक्तो वर्तते, शक्तो भवामि, तद्वदतु इति कलिः कलिः इदानीं राजानं प्रति उवाच। तदानीं सूतः वदति, अभ्यर्थिस्तदा तस्मै स्थानानि कलये अकरोत्, द्यूतं पानं स्त्रियः सूना यत्र अधर्मश्चतुर्विधः। यत्र चतुर्विधः अधर्मः आविर्भवति तस्मिन् स्थले तव वासः भवतु। अधर्मः कुत्र अवतरति? यस्मिन् प्रदेशे द्यूतं भवति अथवा पानं भवति, दुष्टस्त्रियः यत्र भवन्ति, वेश्यास्त्रियः, अनन्तरं यत्र पुनः पुनः प्राणिहिंसा भवति, तेषु चतुर्षु स्थानेष्वपि तव वासः भवतु, भवतः वासः भवेत्। यतः तेषु स्थानेषु किं भवति? यत्र द्यूतं भवति तत्र असत्यं भवति, यत्र मद्यपानं भवति तत्र मदः भवति, यत्र स्त्रीसङ्गः भवति तत्र विषयासक्तिः वर्धते, यत्र हिंसा भवति तत्र दयाभावः, निर्दयता आविर्भवति। एवञ्च चतुर्विधोऽपि अधर्मः तत्र अवतरति। अतः तेषु प्रदेशेषु तव वासः भवेत् इति कलिं प्रति 4 स्थानानि प्रदत्तानि परीक्षित राज्ञा। परीक्षित राजेन एवं 4 स्थानानि दत्तानि। पुनश्च याचमानाय जातरूपम् अदत् प्रभुः, ततो नृतं मदः कामो रजो वैरञ्च पञ्चमम्। अनन्तरं पुनः कलिः उवाच, 4 स्थानेषु यद्यपि मम वासः भवति, भवतु नाम, अथापि अन्यत् किञ्चित् 5मं स्थानं मां प्रति प्रदेहि इति प्रार्थितवान्। यतः सर्वेषां कलियुगे कलेः आवेशः सर्वत्र भवेत्, अतः किञ्चित् विशेषम् एकं स्थानं मां प्रति प्रदेहि इति कलिः याचते। तदानीं सुवर्णं वर्तते किल, तत् सुवर्णे कलेः आवासस्थानं कल्पितवान् राजा। सुवर्णमध्ये कलिः तिष्ठति। यतः यत्र सुवर्णं भवति, येन सुवर्णं ध्रियते, यस्य सुवर्णे पुनः इच्छा भवति, तस्मिन् स्थले असत्यं भवति, मदः भवति, विषयासक्तिर्भवति, निर्दयता भवति। एवं विशेषरूपेण परस्परं वैरञ्च जागर्ति। यत्र सुवर्णं भवति, यदि सुवर्णम् अस्माभिः स्वीक्रियते तर्हि साक्षात् वैरं तत्र जायते। अतः सुवर्णाख्यं स्थानं मां प्रति प्रदेहि इति कलिः राजानम् उवाच। अमूनि च 5 स्थानानि हि अधर्मप्रभवः कलिः औत्तरेण दत्तानि न्यवसत् तन्निदेशकृत्। एवं 5 स्थानानि स्वीकृतवान् कलिः, परीक्षित राज्ञः आज्ञामपि स्वीकृतवान्। एवञ्च तस्मिन्नेव स्थले इदानीं कलियुगे कलिः निवसति विशेषरूपेण।
अतः अत एतानि न सेवेत बुभूषुः पुरुषः क्वचित् विशेषतो धर्मशीलो राजा लोकपतिर्गुरुः। अतः एतानि स्थानानि सज्जनैः नैव सेवितानि भवेयुः। कदापि सज्जनैः एतेषु स्थानेषु सज्जनानां सहवासः न भवेत् इति उच्यते। तत्रापि विशेषरूपेण क्षत्रियाणां पुनः मद्यपानम् अनन्तरं स्त्रीसङ्गः पशुहिंसा इत्यादि विषयेषु कलिप्रवेशः भवति। यदि तत्र यदि राजा गच्छति विशेषरूपेण कलिः तस्मिन्नाविष्टो भवति। यतः परन्तु स्त्रीसङ्गः भवेद्वा न वा इति विचारे गृहस्थाश्रमिणां पुनः स्वस्त्रीसङ्गः विहितः, परस्त्रीसङ्गः निषिद्धः। पशुहिंसा निषिद्धा, परन्तु यागीय पशुहिंसा अंगीकृता। एवं शरीरस्य पावित्र्यार्थं यदि किंचित् अंगुलीयकं यदि ध्रियते तर्हि दोषो न भवति इति उच्यते। एतद्विहाय अन्यत् यत् स्वीकरोति तर्हि तत्र कलेरावेशः अवश्यं निश्चितो वर्तते। कलिः सत्यं तत्र प्रविशति। अतः राज्ञां पुनः एतेषु प्रदेशेषु कदापि संपर्कः संसर्गः न भवेत् इति सूतपुराणिकः शौनकादीन् प्रति अवोचत्। एवं बलिप्रतिपत् इति वर्तते। पुनः दीपावली प्रसंगे बलिप्रतिपत् भवति। तदानीं तस्मिन् दिने द्यूतक्रीडा भवति, क्षत्रियाणां मद्यपानं भवति। परन्तु केषुचित् दिनेषु मध्ये तत्रापि क्षत्रियाणां कृते अवकाशः प्रकल्पितः, अन्येषां कृते नैव कल्पितः। एवं गृहस्थानां कृते स्वस्त्रीसङ्गः, पशुहिंसा, याज्ञीय पशुहिंसा अंगीकृता। अनन्तरं पवित्र अंगुलीयकम् इति यद्वर्तते एवं स्त्रीणां कृते यत् अवश्यं धारणीयं वर्तते सुवर्णादिकं तावत् तत्र स्वीकर्तुं नैव निषेधो भवति इति उच्यते। अतः शास्त्रविहितं यन्न भवति मद्यपानादिकं तदत्र निषिद्धं। तस्मिन् स्थले कविः विशेषरूपेण आविष्टो भवति इति उच्यते। वृषस्य नष्टान्न त्रीन्न पादान् तपः शौचं दयामिति प्रतिसन्धद आश्वास्य महीञ्च समवर्धयत्। एवं क्रमेण परीक्षित राजा किं कृतवान्? कलेः निग्रहं कृतवान्। अनन्तरं धर्मदेवता अत्यन्तं सन्तुष्टा भवति। इदानीं तपः, शौचं, दया इति या त्रिपादाः ये नष्टाः पूर्वं ते पुनः पादाः तदानीमेव समागताः। एवञ्च अयञ्च धर्मदेवः इदानीं चतुष्पादो राजते। भूदेवी अपि इदानीं सन्तुष्टा भवति। यतः सोपरि कलिः सर्वत्र नैव वसति इति दृष्ट्या भूदेव्यारपि अत्यन्तं सन्तोषः समजनि। एवं क्रमेण राजा पुनः तत्र आश्वास्य तद्वदेव समाचरितवान्। स एष एतर्हि अध्यास्त आसनं पार्थिवो उचितं पितामहेन उपन्यस्तं राज्ञा अरण्यं विवीक्षत। एवं धर्मराजः वर्तते। महाप्रस्थानस्य गमनात् पूर्वमेव परीक्षित राजानं स्वीकृत्य सिंहासने तम् उपविश्य अनन्तरं तत्र गतवान्। सिंहासने परीक्षित राजा वर्तते इदानीम्। एतत् सर्वं सार्थकम् अभूत् इति उच्यते। आस्ते अधुना स राजर्षिः कौरवेन्द्रश्रियोल्लसन् गजह्वये महाभागश्चक्रवर्ती बृहच्छवाः। अनन्तरं विशेषरूपेण राज्यसम्पदा
शोभितः अयं परीक्षितराजः धर्मेण राज्यभारं वहन् चक्रवर्ती पदव्याम् अलङ्कृतः सः गजगह्व हस्तिनावती इति वर्तते तत्र गजाह्वयः इति उच्यते गजाह्वय मध्ये विशेषरूपेण शोभमानः इदानीं परीक्षितराजः वर्तते इत्थं भूतानुभावोऽयम् अभिमन्युसुतो नृपः यस्य पालयत क्षोणीं यूयं सत्राय दीक्षितः अनन्तरं सूतपुराणिकः वदति शौनकादीन् प्रति तस्य प्रभावेन इदानीं लोके धर्मः स्थिररूपेण वर्तते अत एव हे शौनकाः निश्चिन्तरूपेण चिन्ताभावेन भवद्भिः सत्रयागे भवतां भागः इदानीं सत्रयागे वर्तते कलिः नैव अस्मान् बाधते कुतः न बाधते परीक्षित राजा कलेः निग्रहं कृतवान् वर्तते यस्य पालयत क्षोणीं यूयं सत्राय दीक्षिताः अतः सहस्रदिनपर्यन्तं यत् सत्रं प्रवर्तते तस्मिन् सत्रे भवन्तः सर्वे दीक्षिताः सन्ति कथं दीक्षिताः सन्ति यतः परीक्षित राजा एवं आदेशं कृतवान् वर्तते कलिः भवतः नैव बाधते इति उच्यते एवं महाभारत महापुराणे प्रथमस्कन्धे सप्तदशोऽध्यायः समाप्तः अनन्तरं पुनः अष्टादशाध्यायस्य प्रारम्भः सूत उवाच यो वै द्रौण्यस्त्रविप्लुष्टो न मातुरुदरे मृतः अनुग्रहात् भगवतः कृष्णस्याद्भुतकर्मणः अनन्तरं द्रौण्यस्त्रविप्लुष्टः न मातुः उदरे मृतः यः मातुः उदरे अश्वत्थाम्ना यदस्त्रं प्रयुक्तं तेनास्त्रेण यद्यपि दग्धः अयं परीक्षित् अथापि नैव मृतिं गतः कुतः भगवतः श्रीकृष्णस्य दयया अद्भुतकार्यम् अत्यन्तं समर्थः भगवान् श्रीकृष्णः अद्भुतकार्यं साधितवान् वर्तते तस्य अनुग्रहेण पुनः उज्जीवितो भवति अयं परीक्षित राजः हरे नमः श्रीकृष्णार्पणमस्तु पुनः कदा इति पश्यामः ततः नैव 10 दिनपर्यन्तं पुनः भागवत प्रवचनं प्रवर्तते पुनः इतः श्वः आरभ्य 10 दिनपर्यन्तं वर्तते ओके हरे नमः हरे नमः हरे नमः हरे नमः हरे नमः